श्रद्धा यत्नौ यदि स्यातां मेधया किं प्रयोजनम् इत्युभवो यदि न स्यातां मेधया किं प्रयोजनम्। सकल भुवन वासिभ्यः सनातन वाङ्मयानुरागिभ्यः अस्माकं प्रियदर्शकेभ्यः च वार्तावल्याः नूतने अंके नमः समर्प्य हार्दं स्वागतं करोमि। अहमेष नारायण दत्तः। अहं च निधिः ज्ञान विज्ञान सदाचार प्रदर्शिकां वेदवाणीं परितः आवृतायां वार्तावल्यां भवतां समेषां सविनयम् अभिनन्दनं करोमि। मनसः पवित्रतायै जीवने सद्गुणप्रवाहाय च महापुरुषाणां वचनानि अस्मदर्थं सिद्ध्यन्ति नूनं प्रकाशस्तम्भस्वरूपाणि। महापुरुषैः ख्यापितानां प्रेरकवचनानां माहात्म्यम् अङ्गीकृत्य तावत् सर्वप्रथमं वयम् आकर्णयामः एतत् नीतिपरकं सुभाषितम्। चलन्ति गिरयः कामम् युगान्तपवनाः हताः कृच्छ्रेऽपि न चलत्येव धीराणां निश्चलं मनः। प्रलय के समय प्रचंड वायु के प्रहार से पर्वत भी विचलित होकर हिलने लगते हैं, किंतु विपत्तियों के बीच भी धैर्यवान का मन अचल और अविचलित बना रहता है। Even mountains lashed by tempestuous winds are shaken and set in motion at the time of dissolution. Yet, amid the gravest trials, the mind of the steadfast remains unwavering and undisturbed. अतीव श्रेयस्करः सुभाषितगतः सन्देशः एषः। अधुना वयं वार्तावल्याः अग्रिमसोपानं प्रति सरामः यदस्ति वार्ता वैविध्य क्षेत्र संयुतम्। सत्यं प्रोक्तम्। देश विदेशगताः प्रमुखाः साप्ताहिक घटनाः अत्यन्तं संक्षिप्य प्रस्तोतुं प्रयत्यते अस्माभिः एताभिः प्रवाही वार्ताभिः। प्रधानमंत्री नरेंद्र मोदी हरियाणा राज्यस्य जींद रेलवे स्थानकात् देशस्य प्रथमाय हाइड्रोजन शक्तिसंयुताय रेलयानाय प्रदर्शितवान् हरितपताकाम्। स्वच्छ हरित शून्योत्सर्जन परिवहन दिशि एतद्धि उन्नत रेलयानाभियान्त्रिक क्षेत्रे देशस्य वर्धमान क्षमतां प्रदर्शयति। प्रधानमंत्री जालंधर नगरात् कृतवान् 75 संख्याकानां पुनर्विकसितानां रेलवे स्थानकानाम् उद्घाटनम्। चण्डीगढ नगरे 47 शतकोटि संवलितानां परियोजनानां कृतवान् शुभारम्भम्। भारतस्य आध्यक्षे बिम्स्टेक इत्येतस्य सुरक्षा शिखर सम्मेलनस्य समारम्भः जातः। राष्ट्रीय सुरक्षा परामर्शदः अजित डोभालः कृतवान् एतस्य अध्यक्षताम्। आतङ्कवादान्तर्जाल सुरक्षाधिकं समेत्य महत्वपूर्ण विषयेषु अभवत् चर्चा। ऐष्मा नीट यूजी इत्येतस्याः परीक्षायाः परिणामः समुद्घुष्टः। भूयोऽपि 11 लक्षसंख्याकाः अभ्यर्थिनः परीक्षायां सफलताम् अवाप्तवन्तः। अवाप्त साफल्येषु प्रत्याशीषु प्रतिशतं 58 मिताः सन्ति बालिकाः। ओडिशा राज्यस्य पुरी नगर्यां विश्वप्रसिद्धा पवित्रा रथयात्रा समारब्धा। प्रभूतसंख्यायां श्रद्धालवः तत्र दर्शनार्थं समागतवन्तः। एतेन सममेव नवदिनात्मिकी एषा यात्रा मासस्यास्य 27 दिनाङ्के सम्पन्ना भवेदिति। फीफा फुटबॉल वर्ल्ड कप इत्येतस्यां प्रतियोगितायाम् अन्तिम दलद्वयस्य जातः निर्णयः। अर्जेंटीना स्पेन इत्येतयोः दलयोः मध्ये स्यात् निर्णायिका स्पर्धा। प्रवाही वार्ताः अस्माभिः समीक्षिताः। अधुना समयः अस्ति भक्तिभावसंवाहिकायाः अध्यात्मसारिकायाः च विशेषप्रस्तुतेः निरूपणस्य। निश्चयेन सद्यः एव भक्तिसहकृतायाः अध्यात्ममूलायाः रथयात्रायाः समारम्भः अभवत्। अद्य तावत् एतां रथयात्रा विशेषतामेव अधिकृत्य वृत्तविशेषस्य विधीयते समुपस्थापनम् इह। नीलाचलनिवासाय नित्याय परमात्मने
बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। शङ्खध्वनिना अथ जय जगन्नाथ इत्येतस्य गगनभेदी जयकारोद्घोषैः गुञ्जायमाना अस्ति ओडिशा राज्यस्य जगन्नाथपुरी। अत्रत्या विश्वप्रसिद्धा श्री जगन्नाथ रथयात्रा केवलं धार्मिकी यात्रा नास्ति, प्रत्युत ओडिशा राज्यस्य आत्मनः अथ सनातनाध्यात्मिकतायाः भव्या अथ अलौकिकी भक्ति परंपरा संवाहिका अस्ति। वातावरणे प्रसृता भक्तिभावना अथ श्रद्धालूनाम् अश्रुपूरितानि नेत्राणि ईश्वरमानयोः मध्ये पवित्र दिव्यालौकिक संबन्धान् प्रमाणयन्ति। यदा भक्ताः जय जगन्नाथ इत्येतस्य उद्घोषेण समं दिव्यं रथम् आकर्षयन्ति तदा ते स्वचेतनां सांसारिक मोहात् मुक्तां कृत्वा मोक्षं प्रति अग्रेसरन्ति। ते भक्ताः भगवता साकम् एकरूपाः भवन्ति। रथयात्रा एषा अद्वितीयां भक्तिं, सार्वजनिक सहभागिताम् अथ सांस्कृतिकं न्यासं प्रदर्शयति। प्रतिवर्षम् आयोज्यमाना रथयात्रा भगवतः जगन्नाथस्य, तस्य भ्रातुः बलभद्रस्य अथ अनुजायाः देव्याः सुभद्रायाः गुण्डीचा मन्दिरं यावत् नवदिनात्मिकी भव्या शोभायात्रा अस्ति, या हि खलु सार्वभौमिक सद्भावनायाः अथ पूर्णसमानतायाः प्रतीकभूता अस्ति। यतो हि यात्रायाम् एतस्यां ब्रह्माण्डस्य स्वामी नाम श्री जगन्नाथः जनेभ्यः आशीर्वादं दातुं दारुरूपेण उपस्थितः भवति। तीव्रगत्या विभाजिते एतस्मिन् विश्वे रथयात्रा आस्थायाः, पावनभक्तेः च अक्षुण्णधारास्वरूपा उच्यते। भगवतः जगन्नाथस्य गर्भगृहात् बहिः मार्गगमनं स्मारयति यत् ईश्वरः भेदभावः नैव करोति। तस्य दृष्ट्यां सर्वे मानवाः समानाः एव। भक्तैः आमान्यते यत् रथरज्जुकर्षणेन जन्म जन्मान्तरीयाणि पापदलानि विनष्टानि भवन्ति, अथ मानसिक शान्तिः आध्यात्मिक विकासः च भवति। यात्रेयं सन्देशं प्रयच्छति यत् जीवनगत रथस्य रज्जुः यदि अस्माभिः भगवते समर्प्यते तदा भक्तिमार्गः सुगमः सरलः च भवति। निसन्देहं तस्य एतादृशी अहैतुकी कृपा अस्माकं हृदयमन्दिरे सर्वदा विराजमाना भवेदिति कामयामहे वयम्। निधिविहितं वार्तावलीवृत्तं डीडी न्यूज़। हरदम तैयार है, बिल्कुल तैयार है, हरदम तैयार है, बिल्कुल तैयार है, जी जाने से तैयार है, इसीलिए तो हम लहरों के पहरेदार हैं। जय भारती, जय भारती, हम हैं नौसेना, हम हैं भारत के सारथी। जय भारती, जय भारती, हम हैं नौसेना, हम हैं भारत के सारथी, सारथी, सारथी। तुझे कॉलेज का टाइम याद है? अरे कॉलेज की यादें छोड़िए, कितनी बातें भूल गया हूँ। तब का बैंक अकाउंट भी याद नहीं है। बैंक अकाउंट पुराना हो तो पता चल सकता है। कहाँ से पता चलेगा? उद्गम से। आरबीआई के उद्गम पोर्टल पे रजिस्टर करके लॉगिन करें और अपने डिटेल्स डालकर 10 साल या उससे पुराने निष्क्रिय खातों को सर्च करें। ओह, बैंक से संपर्क करके खाता सक्रिय बनाओ। ये तो बहुत आसान है यार। तो आज की चाय तेरी तरफ से। आरबीआई कहता है जानकार बनिए, सतर्क रहिए। काम रुकना नहीं चाहिए पर खुजली रुकनी चाहिए, इसलिए सपट डॉक्टर स्किन लोशन। काम चालू, खुजली बंद। 128 सालों से दांत का आखिरी इलाज। कमाल है साहब, आपका परिवार आपके भरोसे बैठा है और आप किस्मत के भरोसे बैठे। थोड़ा सोचिए, कल अगर आप दुर्भाग्यवश नहीं रहे तो उनका साथ किस्मत नहीं पॉलिसी बाजार से लिया हुआ टर्म इंश्योरेंस देगा। परिवार के लिए इतना तो कर ही सकते हैं ना आप।
परिवार सबसे पहले। पॉलिसी बाजार पे 1 करोड़ का टर्म इंश्योरेंस सिर्फ 410 रुपए हर महीने से शुरू होता है। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। बढ़ता है, खेलता है, झूलता उछलता है, दौड़ता कभी कभी दौड़ कराता है, आगे आगे बढ़ता है इंडिया, अमूल दूध पीता है इंडिया। छोले बने तो गोल्डी छोले मसाले, जहाँ जाए रिश्ते बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। अयि अध्यात्म अवधान प्रियाः संस्कृतश्रेया सदा अनुरक्ताः च सुहृद्दर्शकाः। अद्यतन संवादक्रमे संस्कृतेन सह अवधानं कथञ्चित् अध्यात्मभावमेव परिपोषयितुं साधितसम्पर्कः अस्ति कश्चन विशिष्टः जनः। नमः वार्तावली वीक्षकेभ्यः। अद्य कश्चन अत्यन्तं विशिष्टः विद्वान् अस्मत्समक्षं राजते। वस्तुतः यः साम्प्रतमेव पद्मभूषणसम्मानेन अपि अलङ्कृतः जातः। असौ अस्ति शतावधानी डॉक्टर रा गणेशवर्यः। महोदय, स्वागतमस्ति वार्तावल्याम् अत्र भवतः आदौ। शतावधानसम्बद्धानि प्रदर्शनानि अत्र भवता तत्र बहुत्र कृतानि। अहं ज्ञातुकामः दर्शकानां कृते यत् किमपि तत्र विशिष्टं तत्र अनुभवः जातम् अत्र श्रावयितुम् अर्हति, यत् द्वारा जनाः मुग्धाः भवेयुः, प्रसन्नमानसाः अपि अवश्यं। स्थूलतया शतावधानस्य स्वरूपं कथयामि, तदनन्तरं किमपि स्वारस्यं तत्र निवेदयामि। अस्तु। 100 जनाः, 100 विद्वांसः तत्र भवन्ति, काव्यरसिकाः, काव्यरचनक्षणाः तत्र विद्यन्ते। ते प्रश्नान् पृच्छन्ति। सर्वे अपि प्रश्नाः पद्यरूपेणेव उत्तरेण घोषयितव्याः भवन्ति। तस्मात् यं कमपि विषयम् अधिकृत्य, यं कमपि विषयम् अधिकृत्य ते पृच्छन्ति। वस्तु सुन्दरं वा कुरूपं स्यात्, प्रौढं वा क्षुद्रं वा स्यात्, परन्तु वस्तु माहात्म्यनिरपेक्ष्यं, वस्तु नैयून्यनिरपेक्षम् अवधानिना पद्यं निर्मातव्यं। तस्मिन् अवसरे 4 वारं पद्यस्य रचना भवति, नाम 4 आवर्तेषु भवति। एकस्मिन् आवर्ते पादमेकं प्रदास्यति, द्वितीये आवर्ते द्वितीयं चरणं, तदनन्तरं तृतीये तृतीयं पादं, चतुर्थे चतुर्थं चरणं, पञ्चमावर्ते सर्वाण्यपि पद्यानि स्मृत्वा एव, यतोहि अवधानिने लेखनसामग्री न दीयते। अवधानी केवलं मौखिकरूपेण सर्वमपि मनसि निधाय व्याख्याति, तथा पद्यानि अपि रचयति। तदवसरे मध्ये मध्ये चित्तविक्षेपकाः विनोदप्रसङ्गाः भवन्ति, काव्यचर्चाः अपि तत्र भविष्यन्ति, एवं सर्वमपि भवति। तत्र तावत् रमणीयाः समस्याः अपि दीयन्ते। गुलुगुग्गुलु गुग्गुलु इति प्रसिद्धा भोजप्रबन्धगता समस्या दत्ता, परन्तु प्रकारान्तरेण पूरणीया इति आसीत्। जम्बूफलानि पक्वानि पतन्ति विमले जले कपिकम्पितशाखाभ्यां गुलुगुग्गुलु गुग्गुलु इति। प्रायेण 36 वर्षेभ्यः प्राक् मदीयं प्रथमम् अवधानं प्राचलति, शतावधानं। तदा बेङ्गलूरुनगरे 18 वर्षदेशीयः यदा भवान् आसीत्, एवं प्रथमं शतावधानं यदा मया अधीतं, तदा सर्वैः एवं समस्यापूर्णं, चित्रकविता, एवं सर्वं बौद्धिकं व्यापारं भवति, बौद्धिकः व्यापारः। पुनश्च अन्यदेकं शतावधानम् अहम् अकल्पयम्। तत्र 10 वस्तूनि दीयन्ते, एकस्यापि वस्तुनः विषये 10 पद्यानि विलिख्यन्ते नाम सहसा कथ्यन्ते आशुरूपेण। तानि सर्वाण्यपि रसमयानि भवन्ति। तथापि शतावधानं निर्व्यूढं। तानि सर्वाण्यपि पद्यानि शतावधान श्रीविद्या इत्यस्मिन् पुस्तके प्रकाशितानि। एवं स्मरणीयानि बहूनि वर्तन्ते, स्मरणीयाः सन्दर्भाः, विषयाश्च विद्यन्ते। किं विधं संस्कृतसाहित्यं समाजाय, नाम नूतनं यथा सोनेट् इत्यादिकं तत्र रच्यमानमस्ति,
तथाविधं संस्कृते किमपि विशिष्टम् इतोपि नाम येन वाङ्मयमपि सिद्धं स्यात्, संस्कृतवाङ्मयमपि सुरक्षितं स्यात्, परम्परा अपि अक्षुण्णा स्यात्, अथा यथायुगं किमपि नवीनमपि स्यात्, किं तत्र विशिष्टं स्यात् भवद्दिशा? संस्कृतस्य शक्तिरेव अभिजातरीतिः। अभिजातरीतिर्नाम भाषाशुद्धिः स्यात्, कल्पनाया सिद्धिः स्यात्, छन्दसां वैविध्यं स्यात्, अलङ्काराणां विनिवेशनमपि भवेत्, एवं सर्वमपि समाकल्य तथा कृतम्। एवं बहवः यत्नाः विहिताः, तत् प्रवर्तते अद्यापि। अस्तु। यथा सर्वे बहवः भूतकाव्यानि लिखितवन्तः, परन्तु कालिदासायैव न दौत्यं किञ्चिदपि प्रेषितं। सत्यं। सर्वैः देशमाध्यमेन इन् स्पेस् नाम एकस्मात् प्रदेशात् अन्यस्मै प्रदेशाय एवं दौत्यं प्रेषितं। मया तु एकस्मिन् काले स्थित्वा अन्यस्मिन् काले नाम अत्र अस्मिन् 19तमे शताब्दे स्थित्वा अहं गुप्तकालस्य महाकविं कालिदासं प्रति सन्देशं प्रेषयामि। अस्तु। तत्तु प्रतिभामाध्यमेन प्रेषयामि इति प्रतिभादूतम् एवं मया विहितम्। अस्तु। वस्तुतः भारतीयज्ञानपरम्पराम् अथ आधुनिकविज्ञानपरम्पराम् आश्रित्य झटिति एव कश्चन श्लोकम् अत्र भवते निवेदयेत्, यत् श्लोकं भवान् पुरस्करोतु तर्हि कथमिव शतावधानिना भवता एवं श्लोकः पुरस्कृतः स्यात्? यतिष्ये ब्रह्मधर्म रसाख्यास्ते, ब्रह्मधर्म रसाख्यास्ते, षड्जमध्यम पंचमाः, षड्जमध्यम पंचमाः, भवेयुर्न श्रुतित्वेन, भवेयुर्न श्रुतित्वेन ज्ञान विज्ञान गीतिषु, ज्ञान विज्ञान गीतिषु। नाम अस्माकं तावत् आधुनिक प्रपञ्चस्य विज्ञानसन्निवेशे तथा अस्मत्परम्परायाः ज्ञानपारम्ये तावत् तत्र ज्ञानविज्ञानगीतानाम् आलपनावसरे काचित् आधारश्रुतिः स्यात्। अस्माकम् आधारश्रुतिस्तावत् धर्म ब्रह्म रसाख्य षड्ज मध्यम पञ्चम श्रुतयः स्युः। ब्रह्म तथा धर्मः तथा रसः इति षड्जः, मध्यमः तथा पञ्चमः एवं स्वराः त्रेधा भवन्ति। तान् स्वरान् आश्रित्य श्रुतयः भवन्ति। षड्जी श्रुतिः, तदनन्तरं मध्यमा श्रुतिः, तत्पश्चात् पञ्चमी श्रुतिः इति एवं श्रुतित्रयमपि भवेत्। धर्मब्रह्मरसयोः रसानां समाहारः भवेत्। अन्यथा आधुनिकप्रपञ्चस्य, अन्यथा पाश्चात्यलोकस्य विज्ञानवैभवम् अस्मद् अस्तित्वस्य विरोधाय कदाचित् भवेत्, उपशान्तिविरोधाय अपि भवेत्। तस्मात् ब्रह्मणि स्थिताः बद्धमूलाः धर्मं चरन्तः वयं रसास्वादनपरायणाः एवं ज्ञानविज्ञानप्रवर्तनं कुर्मः इति भावः। अस्तु। अन्तिमः प्रश्नः मम। आधुनिकयुवजनान् तत्र संस्कृतं प्रति अथ च शतावधानकलां प्रति प्रेरयितुम् अत्र भवतः किं सन्देशवचनं स्यात्? सन्देशं दातुं नाहं गरीयान्, नाहं वरीयान्श्च। भवान् प्रेरकः वस्तुतः। आम्। प्रार्थनरूपेण किञ्चित् वक्तुकामोऽस्मि। संस्कृतस्य अनन्यता अपि ज्ञापयितव्या। तन्नाम इदानीं संस्कृते बहवः सन्ति विषयाः, बहूनि सन्ति काव्यानि, बहवः सन्ति शास्त्रग्रन्थाः, किन्तु संस्कृतस्य अनन्यता क्व वर्तते इति। भाषामूला सा अनन्यता। यतोहि कण्टेण्ट् इति कथयामः खलु, वस्तु तावत् परमार्थस्तावत् सर्वथा अनुवादरूपेण अपि लब्धुं शक्नुवन्ति जनाः। तस्य लाभः अवश्यं शक्यते एव परिगृहीतुं, किन्तु रूपं तद् अन्यथा भवति। तन्नाम जयदेवकविः अनुवादातीतः भवति, अथवा नैषधीयकर्ता श्रीहर्षः अनुवादातीतः भवति। यतोहि तत्र भाषायाः सौन्दर्यम्, अर्थान्तरवैचित्र्यम् एतत् सर्वं तावत् अनितरसाधारणं। तस्मात् युवजनानां मनसु एवं संस्कृतस्य अनन्यता, अगतिकगत्या संस्कृतमेव शरण्यं, न अनुवादमाध्यमेन, न चाट् GPT माध्यमेन, न जेमिनी आर्टिफिशियल् इंटेलिजेंस माध्यमेन एवं न शक्यते संस्कृतं निबध्नातुं। केवलं तदेव, यथा श्रोत्रियं ब्रह्मनिष्ठमेव अभिगच्छेत् इति आहुः शास्त्राणि, ता संस्कृतमेव जनाः गच्छेयुः।
तथा अनन्यता साक्षात्कारेण करणीया अनन्यतायाः साक्षात्कारः करणीयः तदा युवजनाः आकृष्टाः भवेयुः यतोहि बुद्धेः निरन्तरं तेजनं शार्पनिङ्ग् तदवश्यं भवितुम् एवं भाषाचमत्काराः उपकुर्वन्ति तदर्थम् अवधानमपि एकं साधनम् इति मन्ये संस्कृतभाषायाः राजनिकी रीतिः नावीन्यं तत्र हेतुर्भवितुम् अर्हति इति एवं युवजनाः आकृष्टव्याः तथा च अस्मन्मौल्यानि कथं वर्तन्ते इति अस्मन्मौल्यानामपि साधनं परमार्थदृशः भवति प्रयोजकाय तदर्थं तस्यामपि दिशि प्रवर्तनीयाः युवजनाः इति भावये अस्तु महोदय बहु शोभनम् अत्र भवदीयप्रेरकव्यक्तित्वेन अथ नाम माधुर्यवचनेन च वस्तुतः अत्र भवतः नूनमस्मदीयाः दर्शकाः उत्प्रेरिताः भवेयुः यत् कथं संस्कृतसाहित्यं विशालम् अथ च सर्वथा सम्प्रेरकमपि साम्प्रतमपि तत्र सिद्धं भवितुमर्हति इति तावतहम् अत्र वार्तावलीगणपक्षतः अथ संस्कृतप्रियवर्गपक्षतः अहं च अत्र पुनरपि भवते धन्यवादान् ज्ञापयामि नमश्च करोमि नमस्काराः अहम् अनुगृहीतः भवतां सभाजनेन एवं वार्तावल्याः उपकारेण नितान्तम् आधमर्ण्यं प्रकटयामि नमस्कारः नमस्कारः असली सपने वो नहीं होते जो हम नींद में देखते हैं असली सपने वो होते हैं जो हमें सोने नहीं देते हाय सर लेकिन क्या इनके सपने साकार होंगे इतने बड़े ई कॉमर्स ऑर्डर के लिए बहुत इन्वेस्टमेंट लगेगी कहाँ से लाऊंगी सर आई एम सॉरी मुझे किसी और के पास जाना पड़ेगा क्या हो जाएंगे इनके सपने चकनाचूर अरे नहीं हुजूर भारत सरकार की PMFME स्कीम है ना माइक्रो फूड प्रोसेसिंग यूनिट्स हैं इनको सपोर्ट करने के लिए हमारी सरकार क्रेडिट लिंक सब्सिडी दे रही अपना माइक्रो फूड प्रोसेसिंग यूनिट शुरू करने या बढ़ाने के लिए पाए 35% सब्सिडी अधिकतम 10 लाख तक जिसे अब फूड प्रोसेसिंग और पैकेजिंग की मशीनरी के साथ ले सकते हैं तकनीकी सहायता भी आज से हम सॉस और चटनी का भी काम शुरू करेंगे मदद करे सरकार तो बढ़ता रहे व्यापार बढ़ता है खेलता है झूलता उछलता है दौड़ता कभी कभी दौड़ कराता है आगे आगे बढ़ता है इंडिया अमूल दूध पीता है इंडिया काम रुकना नहीं चाहिए पर खुजली रुकनी चाहिए इसलिए सपट डॉक्टर स्किन लोशन काम चालू खुजली बंद 128 सालों से दांत का आखिरी इलाज पर्यटन केवल घूमने फिरने तक सीमित नहीं बल्कि संस्कृति रोजगार और आर्थिक विकास का मजबूत आधार है प्रधानमंत्री श्री नरेंद्र मोदी की मंशा अनुरूप और मुख्यमंत्री डॉक्टर मोहन यादव के नेतृत्व में मध्य प्रदेश का पर्यटन अब अंतर्राष्ट्रीय स्तर पर नई पहचान बना रहा है वसुधैव कुटुम्बकम की भावना के साथ मध्य प्रदेश देश विदेश से आने वाले हर पर्यटक का आत्मीय स्वागत कर रहा है मध्य प्रदेश आके हमें प्रकृति संस्कृति और आध्यात्मिकता का अनुभव हुआ यहाँ की साफ सफाई व्यवस्थाएं और लोगों का अपनापन हमारी यात्रा को यादगार बना गया मध्य प्रदेश सरकार का बहुत बहुत धन्यवाद ग्रामीण पर्यटन वेलनेस और इको टूरिज्म जैसे नए क्षेत्रों पर विशेष फोकस के साथ मध्य प्रदेश सतत विकास और बेहतर पर्यटन अनुभव की दिशा में तेजी से आगे बढ़ रहा है धार्मिक पर्यटन की दृष्टि से और अन्य पर्यटकों की दृष्टि से अगर कोई पर्यटक आए किसी राज्य में हाँ हमें गर्व है मध्य प्रदेश वो स्थान है जहाँ सर्वाधिक रूप से टूरिज्म का सेक्टर सबसे अच्छी गति से बढ़ा गोल्डी छोले मसाले जहाँ जाए रिश्ते बनाए गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी जो रखे मसालों को हर समय फ्रेश साधु प्रेरकः संवादः तावत् बुद्धिविकासात् परमिदानीं भक्ति सहकृता करणपेया संगीतनिर्झरी समाश्रिता प्रस्तुतिः प्रतीक्ष्यमाणा स्यात् अस्मदीय दर्शकैः तर्हि अद्य रथयात्राद्यवसरस्मारकं भगवन्तं जगन्नाथं प्रति प्रणतिभावसंवर्धकं स्तोत्रांशविशेषं वयं पश्यामः शृणुमः च माधवी मधुकरझा स्वरं च अत्र त्रेतायुगे रावणमेव हन्तुं रामस्वरूपं धृतवन्तमेकं धर्मावतारं भुवनैकवन्द्यं देवं
साधु कालो हि बलवान् तस्य सीमा च नियता अतः अर्धहोरावधिकस्य एतस्य अङ्कस्य विरामार्थम् अनुज्ञा देया भवद्भिः। अग्रिमे सप्ताहे पुनरपि नूतन वार्ताभिः अभिनव प्रतिवेदनेन नव साक्षात्कारेण अथ नवीन संस्कृत संगीत निर्झर्या च सहकृताः वयम् आयास्यामः। तावत् कुशलिनः भवन्तु, संस्कृतस्य सेवायां च संलग्नाः भवन्तु। पुनर्मिलामः। जयतु संस्कृतं, विजयतां च भारतम्। हरत्वं संसारं द्रुततर